लिंगानुशासनं प्रथमं काण्डम् अथवारिवर्गः समुद्रोऽतिरपूर्वारपारावारसैर्पदिः उदन्नामुदधिस्सिन्धुस्वरस्वां सागरो नभः यत्नाकरो जलनिधिर्याधुपतिरपां पतिः तस्य प्रभेदा क्षीरोदलवणोदस्तदा परे पापस्त्रीभूमिवार्वारिसलिलं कमलं जलम् पयःकीलालमृतं दीपनं भुवनं मणम् कबन्धमुदितं वातः पुष्करं सर्वतोमुखम् अम्बोनस्तो यपानीरनीरक्षीराम्बुषं परं नेहपुष्पं कलशस्त्रिसुद्वेनाप्यमं भङ्गस्तरुङ्गऊर्निर्वास्यां वीचिरथोऽंशु मत्सूल्लोलकल्लो लौ स्यादावर्तो भसां समः पृषन्ति बिन्दुपुषदा पुमांसो विपृषस्त्रिया चक्राणि पुटभेदास्य भ्रमाश्च जलनिर्गमाः कूलं रोषश्च तीरं च प्रतीरं च तटं त्रिषु पारावारे परावाची तीरे पत्रं तदं तदं द्वीपो श्रियामन्तरीपं यदन्तर्वारिणस्तडं तोयोथितं तत्पुलिनं थैगतं सिगदामयम् निषद्वरस्तु लम्बालपङ्को स्त्रीशादकद्गमौ जलोच्छ्वासाः परिवाहाः पूवकासु विदारकाः माव्यं त्रिलिङ्गं नौताये श्रियां नौस्तरणस्तरिः उडुपं तु प्लवः कोलस्रोतोऽम्बुधरणं ततः आदरस्तरपण्यं स्यात् द्रोणीकाष्ठाम्बुवाहिनी छायान्त्रिकः साम्यात्रिकः स्फोटानि कर्णधारस्तु नाविकः नियामकाः कोतवाहाः कूपको गुणवृक्षकः नौकादण्डः क्षेपणी स्यादरित्रं केणिपातकः अभ्रिस्त्रीकाष्ठकुद्दारस्येकपात्रं तु शेषणम् क्लीवेर्धनावन्नावोर्धेतीतनौकेतिनो त्रिषु दृष्ट्वा गाधा प्रसन्नोच्च करुषो नष्टाविलः निम्नं गभीरं गम्भीरमुत्थानं दद्विपर्ये गाढमतलस्पर्शे कैवत्येदा नदीवरौ नष्टेತು ಸರಿ ಸರಿಯಾ आनायः पुंसृजालं स्यात् क्षणसूत्रं पवित्रकं मत्स्याधानी कुबेरी स्यात् वडिशं मत्स्यवेदनं पृथुनो माशसो मत्स्यो मीनो वैशारिणोऽण्डजः विशारश्च कुली च गडकश्च कुलार्भकः सहस्रदं स्त्रःपाठीनौ लूपी शृगसमौ नलमीनश्चिलिशिमः प्रोष्ठीतु शफरीद्वयोः क्षुद्राण्डमस्य सङ्घातः पोताधानमथो शशाः रोहितो मुद्पुरश्चारराजीवस्य कुलस्तिमिः तिमिङ्गलादयश्चाथयादांसि जलजन्तवः तद्भेदाशि सुमारो दृढङ्गवो मकरादयः स्यात्कुलीरः कर्कटकः कूर्मे कमठगच्छपौ राहो वराहो वहारो नक्रस्तु किमसर्य कुम्भीरो समहीलता गण्डूपदः किञ्चुलकः निहाका गोधिका समे रक्तपातु जलौकायां स्त्रियां भूम्निर्जलौकसः मुक्तास्फोटः स्त्रियां सुप्तिः शङ्खस्यात् अम्बुरी स्त्रियौ कम्बुरस्त्रियौ शङ्खस्यात् कम्बुरस्त्रियौ क्षुद्रशङ्खा शङ्खनकाः जलसुप्तयः भेके मण्डूकवर्षाहु चालूरप्लव दर्दुराः शिलीगण्डूपदी भेकी वर्षाभ्री तुलिकी मद्गुरस्य प्रिया शृङ्गी नृणामादीर्घकोशिका जलाशयो जलाधारः तत्र गाधजलो हृदः स्यात्कुलीरः कर्कटकः कूर्मे कमठगच्छपौ राहो वराहो नक्रस्तु कुम्भीरो समहीलता गण्डूपदः पुनः वदतु तत्र ग्राहः तत्र
ग्राहो वहारो नक्रस्तु कुम्भीरो समलीलता गण्डूपदः किञ्चुलकः निहाकागोधिकः समे रक्तपातु जलौकायां स्त्रियां भूमिजलौकसः मुक्ता स्फोटस्त्रियां सुप्तिशङ्कस्यात्कम्बुरस्त्रियौ क्षुद्रशङ्खा शङ्खणकाः शम्भूका जलशुक्रयः मेघे मण्डूकवर्षा पूषालूरप्लवदर्दुराः शिलीगण्डूपदीवेगी वर्षाप्वीगमठीतुलिः मद्गुरस्य प्रिया शृङ्गी दुर्नामारीतकोशिका जलाशयो जलाधारस्तत्र आगाथजलो हृदः अत्र एतत् आना अत्र अत्र आरभ्य पुनः एकवारम् आनाय पुंसजालं स्यात् सूत्रं पवित्रकं मत्स्यहानि कुबेरी स्यात् भविषं मत्स्यपेदनं कुसुरोमाचशो मत्स्यो मीनो वैशायिनोण्डजः विसारशकुलीच्छाथगडकश्चकुलाथकः सहस्रं स्त्रपाठीन उलोपि शिशुकस्तमौ नलमीनश्चिलिचिमः प्रोष्ठितसहरीभ्योः क्षुद्राणमत्यसम्पादपोतानामसोजसाः लोहितमपुरशालराजीव शकुलस्तिमिः तिमिङ्गलादयश्चातयादां जलजन्तवः तद्भेगाशमारोदशङ्कवोपकरादयः चाकुलीरः कर्कटको घूर्मेकमठिगच्छभो राहो वहारो नक्रस्तुकुम्भीरो समशीलता मण्डूपदः किञ्चुलको निहाकागोधिका समे रक्तपातो जलौकायां स्त्रियां भूमि जलौकसः मुक्ता स्फोटस्त्रियां शुक्तिशङ्कः स्यात् कम्बुरस्त्रियौ क्षुद्रशङ्का शङ्कणकाः शम्भूका जलशुक्तयः हेके मण्डूकवर्षाः शालोलप्लवदर्दुराः शिलीगण्डूपदीपेकी वर्षात्वीकमठीतुलिः मद्गुरस्य प्रिया शृङ्गी दुर्नामारीककोशिका जलाशयो जलाधारस्तत्र जलो हृदः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः अस्तु श्वः मिलिष्यामः धन्यवादः।